वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति नवाह्निकमहाभाष्यस्य सप्तमे आह्निके मिदचोऽन्त्यात् परः इति सूत्रमाश्रित्य पाठः प्रचलिष्यति। अस्मिन् पाठे मुख्यांशाः भवन्ति यथा आगमशब्दनिर्वचनम्, अस्य सूत्रस्य लघुव्याख्यानं, स्थानेयोगत्वस्य प्रत्ययपरत्वस्य च अयमपवादः इति निरूपणं। नाम षष्ठी स्थानीयोगा इति सूत्रानुसारेण स्थाने प्राप्तस्य आगमस्य अपवादोऽयं विधिः इति। एवं प्रत्ययः परश्च इति नियमानुसारेण परत्वात् प्राप्तः यः मित् तस्य प्रत्ययपरत्वस्य अपवादत्वम् इदम् अपवादत्वेन इदं सूत्रमारब्धम्। एवं असंभवे बाधकत्वम् इति नियमस्य प्रस्तावना, तथा न सत्यपि संभवे बाधनं भवति इति लौकिकदृष्टान्तपरसरं निरूपणम्। अन्त्यात् पूर्वो मश्चेर्मित् इत्यादि वार्तिकस्य आवश्यकता, एवं भर्जिमर्च्योश्च इति वार्तिकस्य निराकरणम् इत्येते अंशाः अत्र प्रस्तूयन्ते। अस्य पाठस्य उपोद्घातत्वेन किञ्चिदिव प्रोच्यते। अष्टाध्याय्यां प्रथमाध्यायस्य प्रथमे पादे सप्तचत्वारिंशत्तममिदं सूत्रं मिदचोऽन्त्यात् परः इति। मिदागमनियामकमिदं सूत्रं। पूर्वमुक्तम् आगमानां त्रैविध्यम् इति। नाम टिदागमाः, किदागमाः, मिदागमाः इति। ये टिदागमाः ते आद्यन्तौ टकितौ इति सूत्रानुसारेण आद्यवयवत्वेन प्रवर्तन्ते। ये च किदागमाः ते तेनैव सूत्रेण नाम आद्यन्तौ टकितौ सूत्रानुसारेण अन्तावयत्वेन प्रवर्तन्ते इति। किन्तु मिदागमः यः अस्ति अयं तु अन्त्यादचः परो भवति इति कथयति इदं सूत्रम्, इति निरूपयति इदं सूत्रम्। अत्र मित् अचः अन्त्यात् परः इति पदविभागः। मिदचोऽन्त्यात् परः इत्यत्र मित् अचः अन्त्यात् परः इति पदविभागः। अन्ते भवः अन्त्यः इति भवार्थे यत्। अनन्तरम् अचः इत्यत्र निर्धारणे षष्ठी। यथा यतश्च निर्धारणम् इति भगवतः पाणिनेः सूत्रम्। जातिगुणक्रियासंज्ञाभिः यत्र एकदेशस्य पृथक्करणं तत्र षष्ठीसप्तम्यौ स्तः इति। यथा नराणां नरेषु वा ब्राह्मणश्रेष्ठः, एवं गच्छतां गच्छत्सु वा धावन् शीघ्रः, गवां गोषु वा कृष्णा बहुक्षीरा। तत्र सर्वत्रापि किञ्चित् सूक्ष्मतया परिशीलयामश्चेत् गवां गोषु वा, छात्राणां छात्रेषु वा इत्येवं बहुवचनं श्रूयते सर्वत्रापि। तद्रीत्या अत्रापि निर्धारणे षष्ठी इत्यत्र नास्ति शङ्का। तर्हि बहुवचनेन भाव्यं, यथा गवां
पूर्वमुक्तं छात्राणाम् इतिवत् नराणाम् इत्यादिवत्। तर्हि अत्र बहुवचनं कुतो नास्ति इत्युक्ते सौत्रत्वात् एकवचनं भवदुक्तं सत्यम्। अत्र वस्तुतः बहुवचनेनैव भाव्यं, किन्तु सूत्रकारेण उक्तत्वात् अत्र एकवचनं भवति इत्यंशः। एवं मिदचोन्त्यात् परः इत्यत्र परशब्दः दिग्वाचकः इति हेतोः अन्त्य इत्यस्मात् प्रातिपदिकात् अन्यारादितरर्थे दिक्शब्दाञ्चोत्रपदा जाहीयुक्ते इति सूत्रेण पञ्चमीविभक्तिर्भवति। अस्याः पञ्चम्याः दिग्योगलक्षणा पञ्चमी इति व्यवहारः। अनन्तरम् अस्य सूत्रस्य उदाहरणानि, एवं स्थानीययोगत्वस्य अपवादत्वे उदाहरणानि, प्रत्ययपरत्वस्य च अपवादत्वे उदाहरणानि, प्रसंगात् दधिब्राह्मणेभ्यो दीयताम् इति लौकिकदृष्टान्तप्रदर्शनं, क्वचित् अस्य सूत्रस्य अप्रवृत्तिः इत्यादिकम् अत्र विचार्यते। पूर्वमुक्तं नाम अत्र पदविभागस्य विषये अचः इति निर्धारणे षष्ठी इत्युक्तम्। अत्र मञ्जूषायामुक्तम् अनेकव्यक्तिविषयकत्वेन अचाम् इति बहुवचने प्राप्ते सौत्रमेकवचनम् इति। नाम एकव्यक्तिविषयकत्वं भवति चेत् एकवचनं वक्तुं शक्यते, किन्तु गवां बहूनां गवां बह्वीनां वा, एवं छात्राणां बहूनाम्, अतः अनेकव्यक्तिविषयकत्वेन अत्र अचामिति बहुवचनेनैव भाव्यं सौत्रमेकवचनम्। अन्त्यः इत्यत्र अन्ते भवः इत्यस्मिन्नर्थे दिगादित्वात् तद्धितः यत्प्रत्ययः। एवं स्थिते अस्मिन् सूत्रे पूर्वसूत्रात् अर्थात् आद्यन्तौटगितौ इति सूत्रात् समस्तमपि नाम आद्यन्तौ इति समस्तपदम् अथापि स्वरितत्वप्रतिज्ञा बलात् आदिशब्दं परित्यज्य केवलम् अन्तशब्दस्यैव अत्र अनुवृत्तिर्भवति। तथा च अचामध्ये यः अन्त्यः तस्मात् परः तस्यैव अन्तावयवः मित् स्यात् इति अस्य सूत्रस्य अर्थः भवति। नाम यत्किञ्चित् प्रातिपदिकं वा यं कञ्चन धातुं वा स्वीकुर्मश्चेत् कस्यचन शब्दस्वरूपस्य मध्ये यावन्तः अचः सन्ति तत्र अन्त्यः यः च भवति तस्मात् परः तस्यैव अन्तावयवः मित् स्यात् इति सूत्रार्थः। उदाहरणं वनानि इति वर्तते। अत्र अकारान्त नपुंसकलिङ्गः वनशब्दः, तस्मात् प्रथमाविभक्ति बहुवचने वन जस् इत्यवस्थायां जस् शोषिः इति सूत्रेण शि आदेशे शकारस्य अनुबन्धलोपे वन इति स्थिते वन इति प्रातिपदिकम् अजन्तमिति हेतोः नपुंसकस्य झलचः इति सूत्रेण अत्र नुम् आगमः विधीयते। अयञ्च नुम् मिदस्ति। प्रकृतसूत्रानुसारं मिदचोन्त्यात् पर इति सूत्रानुसारेण अत्र वन इत्यत्र द्वौ अचौ स्तः। वकारोत्तरवर्ती अकारः एकः एवं नकारोत्तरवर्ती अकारश्च। अतः अन्त्यः अच् इत्युक्ते नकारोत्तरवर्ती अकारः, तस्मात् परः भवति तस्यैव अन्तावये भवति अयं नुम्। उकारमकरणमण्डलोपे वनन् इति जातम्। सर्वनामस्थाने चासम्बुद्धौ इति सूत्रेण नकारोत्तरवर्तिनः अकारस्य उपधाभूतस्य दीर्घे कृते वनान् वनानि इति। एवं झलन्तस्य उदाहरणं भवति यशांसि इति। अत्रापि पूर्वत् यशस् इति नपुंसकलिङ्गात् प्रातिपदिकात् प्रथमा बहुवचने जस्प्रत्यये जस्यशोषिः इति सूत्रेण शि आदेशे शकारस्य अनुबन्धलोपे यशस् इति स्थिते यशस् इति सकारान्तं प्रातिपदिकं। सकारः झल् भवति। एतावता इदं झलन्तं भवति इति हेतोः अनेनैव सूत्रेण अर्थात् नपुंसकस्य झलच इति सूत्रेण नुमागमः भवति। तथा च
యశన్స్ ఇ ఇతి స్థితే శాంతమహత సంయోగస్య ఇది సూత్రేణ బుధాయాః దీర్ఘే కృతే యశాన్స్ ఇ అనంతరం నశ్చాపదాంతస్య ఝలి ఇది సూత్రేణ నకారస్య స్థానే అనుస్వారే కృతే యశాంసి అనయా రీత్యా నుమ్ ఆగమ విధానే అత్ర ఉదాహరణద్వయం ప్రదర్శితం వనాని ఇతి ఏవం యశాంసి ఇది చ ఏవం స్థితే స్థానే యోగత్వస్య ప్రత్యయపరత్వస్య చ అపవాదోయం ఇత్యుక్తం సహ అంశః కించిదత్ర విచార్యతే ఆరంభే ఏవ ప్రశ్నः కృతः కిమర్థమిదముచ్యతే ఇతి नाम इदं सूत्रं किमर्थं नाम इदं किं विधिसूत्रं वा नो चेत् परिभाषासूत्रं वा नियमसूत्रं वा कीदृशं भवति इत्युक्ते मिदचोन्त्यात् पर इति स्थान परप्रत्ययापवादः इति अपवादसूत्रमिदं भवति मिदचोन्त्यात् परः इति कस्य अपवादः इत्युक्ते स्थान परप्रत्ययापवादः इति मिदचोन्त्यात् परः इत्युच्यते स्थाने योगत्वस्य प्रत्ययपरत्वस्य च अपवादः स्थाने योगत्वस्य तावतु कुण्डानि वनानि यशांसि पयांसि पूर्वत्र प्रक्रिया उक्ता वनानि यशांसि इत्यत्र तदेव अत्र पुनः विचार्यते एवं प्रत्ययपरत्वस्य उदाहरणं भवति भिनत्ति छिनत्ति इति सम्प्रति किमर्थमिदमुच्यते इति प्रश्नस्य समाधानमुक्तं मिदचोन्त्यात् पर इति स्थान परप्रत्ययापवादः इति तत्र भाष्यकाराणाम् आशयः विवरीयते अस्मिन् वार्तिके वार्तिकं कथमस्ति स्थान परप्रत्ययापवादः इति वर्तते अत्र स्थानशब्दः एकदेशम् अनुकरोति अर्थात् पदैकदेशन्यायेन वा कथञ्चित् यथा देवदत्तः इति वक्तव्ये देवः इत्युच्यते दत्तः इत्युच्यते तथापि यथा बोधो भवति तद्रीत्या प्रकृतेपि स्थान इति शब्देन षष्ठीस्थाने योगा इति सूत्रस्य ग्रहणम् अत्र स्थाने योगः यस्याः इति बहुव्रीहि समासे सति निपातनात् एकारादेशो भवति वस्तुतः स्थानानि योगसु इति स्थिते बहुव्रीहि समासे नाम स्थाने योगः यस्य बहुव्रीहि समासे अनेकमन्यपदार्थीयसूत्रेण बहुव्रीहि समासः कृतः सुपो धातुप्रातिपदिकसूत्रेण यथा सुप्रत्ययस्य लुक् भवति ङि इति प्रत्ययस्यापि लुकि कृते सति स्थानयोगः इति स्यात् किन्तु अत्र समासे कृतेपि समासोत्तरमपि एकारः तत्र श्रूयते इत्युक्ते कारणं भवति निपातनम् अन्यथा प्रयोगे प्राप्ते अन्यथा प्रयोगकरणं निपातनं नाम स्थानयोग इति प्रयोगे प्राप्ते स्थाने योग इति एकारान्तघटिततया निर्देशः यः भवति तस्यैव निपातनम् इति व्यवहारः अनन्तरं अत्र परप्रत्ययापवादः इत्युक्तं वस्तुतः प्रत्ययः परश्च इति सूत्रद्वयं प्रत्ययः सर्वदा परो भवति नाम वक्ष्यमाणः यः प्रत्ययः अस्ति स सर्वोऽपि परः भवति इति सूत्रक्रमः कथमस्ति प्रत्ययः परश्च इति अतः वार्तिककारेण अत्र कथं वक्तव्यमासीत् इत्युक्ते प्रत्ययपरत्वस्य अपवादः इति वक्तव्यमासीत् किन्तु परप्रत्यय इत्युक्तं कथम् इत्युक्ते राजदन्तादिषु परम् इति सूत्रानुसारेण अत्र परशब्दस्य पूर्णनिपातो भवति यथा दन्तानां राजा दन्तराजः इति वक्तव्यं किन्तु राजदन्तः इति राजनशब्दस्य तत्र पूर्णनिपातः भवति दन्तशब्दस्य परिनिपातः भवति राजदन्तादिषु परं तद्वत् अत्रापि परप्रत्ययः इत्यत्र प्रत्ययपरत्व इति प्राप्ते सति पर इति शब्दस्य पूर्णनिपातः प्रत्ययशब्दस्य परिनिपातः इत्येवं भवति इति एवञ्च किम् आगतम् इदं सूत्रम् अर्थात् विदुषोऽन्त्यात् परः इति सूत्रं षष्ठीस्थाने योगा इति सूत्रस्य परश्च इति च सूत्रस्य अपवादः इति निष्पन्नम्
अत्र स्थानीयोगत्वस्य अपवादः इत्यत्र कुण्डानि पूर्वं वनानि इत्युक्तं तद्वदेव अत्रापि कुण्डा जस् कुण्डा शी कुण्डा इ नुमागमे कुण्डन् इ उपधा दीर्घे कृते कुण्डान् इ योजने सति कुण्डानि इति यदि इदं सूत्रं न स्यात् मिदचोन्त्यार्घसूत्रं नास्ति चेत् कुण्ड शी नाम कुण्ड इत्यवस्थायां नपुंसकस्य झलचैः सूत्रणीयः नुमागमः विधीयते अयं नुमागमः एतत् सूत्राभावे अन्त्यस्य प्रवर्तेत अयं नुम् नाम कुण्ड इत्यत्र यः अकारः वर्तते तस्य स्थाने प्रवर्तेत कुतः इत्युक्ते नपुंसकस्य झलचः झलन्तस्य अजन्तस्य इति वर्तते हेतोः तस्य अचः स्थाने अयं स्यात् नुमागमः अतः षष्ठीस्थानिकसूत्रस्य अपवादते इदं सूत्रमुक्तमिति हेतोः षष्ठीस्थानिकसूत्रमत्र न प्रवर्तते अतः अन्त्यादचः परो भवति इति एवं प्रत्ययपरत्वस्य उदाहरणं भवति भिनत्ति अथवा छिनत्ति अत्र भिदुल विदारणे इति धातुः वृद्धादिगणे अयं पठितः तस्माद् वर्तमाने लट् तेबादेशे सति भिद्ति इति स्थिते वृद्धादिभ्यः श्नम् इति सूत्रेण श्नं विकरणः उक्तः वस्तुतः अयं श्नं प्रत्ययः भवति इति हेतोः प्रत्ययः परस्य सूत्रानुसारेण भिद धातोः परत्वेन स्यात् किन्तु अयं मिदस्ति इति हेतोः श्नं मिदस्ति इति हेतोः परश्चैति सूत्रं बाधित्वा प्रकृतसूत्रानुसारेण अन्त्यः अचित्युक्ते अत्र व्यपदेशवद्भावेन भिदु इत्यत्र इकारः स एव आदिः भवति स एव मध्यः भवति स एव अन्त्यः भवति इति हेतोः अत्र इकारात् परतेन नुमागमे सति भिनद् ति इति स्थिते खरिचि इति सूत्रेण चर्ते कृते दकारस्य स्थाने तकारे भिनत् ति भिनत्ति एतावता किं जातं स्थानेयोगत्वस्य अपवादः इत्यत्र कुण्डानि वनानि इत्युदाहरणम् एवं प्रत्ययपरत्वस्य अपवादः इत्यत्र भिनत्ति शनिति इति उदाहरणं भवति अतः यदि इदं सूत्रं न स्यात् बिन्दुचोन्त्यादिसूत्रं नास्ति चेत् तत् सूत्रद्वयानुसारेण अनभीष्टं रूपं स्यात् इति हेतोः अस्य सूत्रस्य आवश्यकता अस्ति इति प्रतिपादितं तदुपरि अत्र आक्षेपः कृतः भवेदिदं युक्तमुदाहरणं कुण्डानि वनानि इति यत्र नास्ति सम्भवः यदयम् अचः अन्त्यात् परश्च स्यात् स्थाने च इति भोः भवता कुण्डानि वनानि इत्युदाहरणं द्वयमिदुक्तं तत् सम्यक् तत्र नास्ति शङ्का किन्तु यशांसि पयांसि इत्युदाहरणं दातुं न शक्यते इति इदं तु अयुक्तं पयांसि यशांसि इति अस्ति सम्भवः यत् अयम् अचः अन्त्यात् परस्य स्यात् स्थाने च इति कः अस्य आशयः इति चेत् असम्भवे बाधकत्वम् इति कञ्चन नियमम् आश्रित्य अयम् आक्षेपः क्रियते अत्र कुण्डानि वनानि इत्यादौ अचः अन्त्यात् नुम् स्यात् परश्च स्यात् चेदपि नास्ति भेदः नाम अन्त्यावयवो वा परावयवो अतः द्वयोः सम्भवस्य अभावेन स्थाने उभयोः सम्भवः अस्ति इति हेतोः स्थानीयोगत्वस्य अपवादः स्यात् अयं विधिः तत्र नास्ति शङ्का किन्तु भवता अन्यदुदाहरणद्वयं दत्तं पयांसि यशांसि तत्र कथं पृच्छति इत्युक्ते पयसु जस् पयसु शी पयसु इ इदानीं सकारस्य स्थाने एव नुं भवतु नास्ति क्षतिः इति कुतः इत्युक्ते असम्भवे बाधकत्वम् इति अतः पयांसि यशांसि इत्यत्र सकारस्य नुं भवति चेदपि नास्ति दोषः ततश्च सकारस्य स्थाने नुं भवतु इति पूर्वपक्षिणः आशयः नाम असम्भवे सति बाधकत्वम् इति नियममाश्रित्य स पृच्छति तत्र उच्यते भोः असम्भवे एव बाधकत्वम् इति नियमः नास्ति
సత్యపి సంభవే బాధకత్వం భవతి ఇది. ఏతదపి యుక్తం భవత పయాంసి యశాంసి ఇత్యత్ర సకారస్య స్థానే నుం భవతు కుండాని వనాని ఇత్యత్ర మాస్తు నామ అత్ర భవితుమర్హతి ఇది. న కథం ఇత్యుక్తే నైవ ఈశ్వరః ఆజ్ఞాపయతి నాపి ధర్మసూత్రకారాः పఠంతి అసంభవే అపవాదైః ఉత్సర్గాः బాధ్యంతాం ఇది. నామ అసంభవే ఏవ అపవాదైః ఉత్సర్గాः బాధ్యంతే సంభవేతు నా ఇతి న వక్తుం శక్యతే. కిం తర్హి లౌకికోయం దృష్టాంతః లోకే హి సత్యపి సంభవే బాధనం భవతి తద్యథా దధి బ్రాహ్మణేభ్యో దీయతాం తక్రం కౌండిన్యాయ ఇది. సత్యపి సంభవే దధిదానస్య నామ దధిదానస్య సంభవే సత్యపి తస్య దధిదానస్య తక్రదానం నివర్తకం భవతి. ఏవం ఇహాపి సత్యపి సంభవే అచాం అంత్యాత్ పరత్వం షష్ఠీస్థానే యోగత్వం బాధిష్యతే ఇది భాష్యకారాణం ఆశయః. అత్ర భాష్యకారాణం యాః పంక్తయః సంతి తత్ర ఏవం వివరణం. అసంభవే అపవాదైః ఉత్సర్గాः బాధ్యంతాం నామ అసంభవే సతి ఉత్సర్గసూత్రాణి అపవాదసూత్రైః బాధ్యంతాం ఇత్యుక్తే బాధ్యంతే ఇతి నహి ఈశ్వరః ఆజ్ఞాపయతి. ధర్మశాస్త్రమపి అత్ర ఈశ్వరः నామ వేదः ఇత్యర్థः. ధర్మశాస్త్రమపి ఇమం అంశం న ప్రస్తౌతి నామ నాపి ధర్మసూత్రకారాः పఠంతి ఇత్యుక్తం. ధర్మసూత్రకారాः నామ ధర్మశాస్త్రమపి ఏవం నియమం న వదతి. కిమితి అసంభవే సతి ఉత్సర్గాः అపవాదైః బాధ్యంతాం ఇతి. కిం తర్హి సత్యపి సంభవే బాధనం భవత్యేవ నామ సంభవే సత్యపి బాధనం భవతి కేవలం అసంభవే ఇది నాస్తి. అత్ర దృష్టాంతః తక్రకౌండిన్య న్యాయః. అత్ర వాక్యం కథమస్తి సర్వేభ్యో బ్రాహ్మణేభ్యో దదిదీయతాం తక్రం కౌండిన్యాయ ఇత్యుక్తే బ్రాహ్మణ సముదాయే కౌండిన్యోపి అన్యతమః. అతః బ్రాహ్మణత్వేన హేతునా తస్యాపి దదిదానం ప్రాప్తం కింటు సత్యపి సంభవే నమ దధిదానస్య సంభవేపి కౌండిన్య ఇతి నామ్నః గ్రహణాత్ అత్ర దధిదానస్య బాధనేన తక్రదానమేవ ప్రవర్తతే. ఏతావత కౌండిన్యస్య విప్రత్వాత్ ఇతరేషామివ బ్రాహ్మణానం అస్యాపి దధిదానం ప్రాప్తం నామగ్రహణపూర్వకముక్తత్వాత్ దధిదాన బాధనేన తక్రమేవ దీయతే. అతః అసంభవే ఏవ బాధకత్వం ఇది ఇమః నాస్తి. యథా అత్రైవ పశ్యామశ్చేత్ వస్తుతః కౌండిన్యస్య దధిదానస్య సంభవः అస్త్యేవ అతః సత్యపి సంభవే బాధనం భవతి ఇది వక్తుం శక్యతే. తథా చ కుండాని ఇత్యాదావివ యశాంసి పయాంసి ఇత్యాదావపి అపవాదత్వాత్ ఇదం సూత్రం ప్రవర్తతే ఏవా ఇది సిద్ధాంతః. ఏవం స్థితే ఉక్తానుక్త దురుక్తానాం చింతా యత్ర ప్రవర్తతే తం గ్రంథం వార్తికం ప్రాహు వార్తికజ్ఞా మనీషిణః ఇది. ఉక్తస్య విషయే నమ పాణినినా యత్ సూత్రముక్తం తత్ర వార్తికారేణ ఆక్షేపः క్రియతే. తాదృశం వార్తికం ప్రకృతే వర్తతే అంత్యాత్ పూర్వోమశ్చేర్మిద్వక్తవ్యః ఇది. ఇది వార్తికం. నామ అస్య సూత్రస్య అంగీకారే దోషः ఆయాతీతి హేతోః తద్దోష నివృత్తయే ఇదం వార్తికం అభ్యుపగతం. కిం ప్రయోజనం అస్య వార్తికస్య ఆశ్రయణే కిం ప్రయోజనం ఇత్యుక్తే
అనుషంగ సంయోగాదిలోపార్థం. అనుషంగలోపార్థం సంయోగాదిలోపార్థం చ అనుషంగలోపార్థం తావత్ మగ్నః మగ్నవాన్ సంయోగాదిలోపార్థం మంక్తా మంక్తుం మంక్తవ్యం ఇది భాష్యం. అత్ర భాష్యస్థపంక్తీనాం ఆశయః వివ్రియతే. యథా మస్యుధాతోః క్త ప్రత్యయ నిష్ఠా ఇది సూత్రేణ క్త ప్రత్యయ కృతే సతి మస్జుత. అయం నుమాగమః న మస్జనశోర్ఝలీతి సూత్రేణ విహితః యః నుం సః మిత్వాత్ అంత్యాదచః పరః భవతి చేత్. నామ వేదచోన్పరి సూత్రానుసారేణ యది అంత్యాదచః పరః భవతి చేత్ మగ్నః ఇత్యాదీని రూపాణి న సిద్ధ్యంతి ఇది. అస్య వార్తికస్య ప్రయోజనద్వయముక్తం. అనుషంగ సంయోగాది లోపార్థం ఇది. అనుషంగః ఇత్యుక్తే ఉపధానకారస్య ప్రాచాం సంజ్ఞ. అనుషంగో నామ ఉపధానకారः ఇత్యర్థः. సంయోగస్య ఆదిః సంయోగాదిః. అనుషంగశ్చ సంయోగాదిశ్చ అనుషంగ సంయోగాదీ. అనుషంగ సంయోగాద్యోః లోపః అనుషంగ సంయోగాది లోపః. అనుషంగ సంయోగాది లోపః అర్థః ప్రయోజనం యస్య తత్ అనుషంగ సంయోగాది లోపార్థం ఇది బహువ్రీహి సమాసः భవతు. బహువ్రీహి సమాసः తిష్టతు. పూర్వం అనుషంగశ్చ సంయోగాదిశ్చ అనుషంగ సంయోగాది అనుషంగ సంయోగాద్యోః లోపః అనుషంగ సంయోగాది లోపః ఇత్యుక్తం. అత్ర ద్వంద్వాంతే శ్రూయమాణం పదం ప్రత్యేకమపి సంబధ్యతే ఇతి న్యాయేన అనుషంగ సంయోగాది లోపః ఇత్యత్ర అంతే యః లోపః శ్రూయతే లోపశబ్దः శ్రూయతే అయం చ లోపశబ్దः ద్వంద్వాత్ పరః. అతః ద్వంద్వాంతే శ్రూయమాణः అయం లోపశబ్దः ప్రత్యేకమన్వేతి ఇత్యుక్తే అనుషంగస్య లోపః సంయోగాదేః లోపః ఇతి. తతః పరం బహువ్రీహి సమాసः క్రియతే ఇతి. అత్ర అనుషంగ లోపార్థమిదం సూత్రం ఇత్యుక్తం. అత్ర ఉదాహరణం భవతి మగ్నః మగ్నవాన్. పూర్వముక్తం అనుషంగः ఇత్యుక్తే ఉపధానకారः ఇతి. ఏతావత కిం జాతం అనుషంగలోపస్య ఇత్యుక్తే ఉపధాభూతస్య నకారలోపస్య విషయే అస్య సూత్రస్య అస్య వార్తికస్య ప్రయోజనమస్తి. యథా మగ్నః మగ్నవాన్. అత్ర తుదాదిగణే పఠిత అయం ధాతుః టుమస్జో శుద్ధౌ ఇతి. తస్మాత్ నిష్ఠా ఇది సూత్రేణ క్త ప్రత్యయ కృతే కకారస్య అనుబంధలోపే మస్జుత. పూర్వోక్తరీత్యా మస్జనశోర్ఝలీయ సూత్రేణ నుమాగమః. యది ఇదం వార్తికం న భవిష్యత్ తర్హి సూత్రానుసారేణ మిదచోన్పరి సూత్రానుసారేణ అంత్యాదచః పరత్వే మస్జు ఇత్యత్ర అంత్యః అచ్ ఇత్యుక్తే పూర్వముక్తం మకారోత్తరవర్తి అకారः అత్ర ఏక एव अस्ति. स एव आदिः स एव मध्यमः स एव अन्त्यश्च इति व्यवदेशद्भवन् भवतु. प्रकृते अन्त्यः सविति हेतोः तत्र नुमागमे कृते अन्त्यादः नुमागमे कृते मन स ज त. इदानीम् अनिदितां हलोपधायाः किञ्चित् सूत्रेण अत्र लोपः इष्टः नकारस्य सः न स्यात्. कुतः इदानीम् उपधाभूतः वर्णः इत्युक्ते त प्रत्ययदृष्ट्या उपधाभूतवर्णः इत्युक्ते सकारः एव भवति न तु नकार इति हेतोः लोपो न स्यात् उपधात्वाभावात्. वार्तिकं स्वीक्रियतां दोषः नास्ति. कुतः वार्तिकारैः किमुक्तं मस्जुधातोः यः मित् आगमः विधीयते अयं नुमागमः सः अन्त्यात् परः भवति इत्युक्तम्. अन्त्यादचः परः इति न. तथा च इदानीं किं भवति मस्नजु इति भवति. नाम मस्जु इत्यत्र अन्त्यः भवति जकारः. तस्मात् पूर्वः नुं भवति इत्युक्ते नाम सकार जकारयोर्मध्ये अयं नकारः आगतः मस्नजु. इदानीं
अनिदितामिति सूत्रेण अनिदितां लब्धा सूत्रेण लोपे उपधायाः लोपे कृते मस्जुत स्को संयोगाद्योरन्ते च इति सूत्रेण सकारस्य लोपे मजुत अनम मनजुत कस्य अनुबन्धलोपे जस्य कुत्वेन गकारे ओदितश्च इति सूत्रेण तत्र तकारस्य स्थाने नकारादेशः कृते नाम अत्र मनसुजु इत्यत्र नकारस्यापि लोपः जातः सकारस्य लोपः जातः। इदानीं केवलं मनजु जकारस्थाने कुत्वमागतं पुनः तस्य कुत्वमागतं करचित् सूत्रेण च मग् न नत्वे कृते मग्नः इति रूपं सिद्ध्यति। इत्थम् एवमेव मग्नवान् इत्यत्र अतः मग्नः मग्नवान् इत्यादौ अनुषङ्गलोपस्यानम् उपधाभूतस्य नकारलोपस्य सिद्ध्यर्थम् इदं वार्तिकम् आवश्यकमेव इति। इदानीं संयोगादिलोपस्य उदाहरणं वक्तव्यं यथा मङ्क्ता मङ्क्तुं मङ्क्तव्यम् इति। पूर्वोक्तैव धातुः टुमस्जो शुद्धौ त्वदादिः तृच् प्रत्ययः क्रियते नुल् तृचौ इति सूत्रेण तृच् प्रत्यये कृते चकारस्य अनुबन्धलोपे पूर्वोक्तरीत्या अत्रापि मश्चनुसोर्धलीय सूत्रेण नुमागमः पुनः पूर्वोक्तरीत्या सूत्रानुसारेण अन्त्यादचः परत्वे नाम मश्चनुसोयं नुमागमः नाम मनसज तृ प्रत्ययः सस्य संयोगादित्व अभावात् अत्र सहकारः यः श्रूयते संयोगादौ नकारः अस्ति नाम न सजानां संयोगः अत्र अस्ति त्रयाणां नकारस्य सकारस्य जकारस्य च अस्मिन् संयोग आदिवर्णः कः इत्युक्ते नकारे एव भवति सकारः नास्ति इति हेतोः स्को संयोगाद्योरन् सूत्रेण सकारस्य लोपः स्यात्। वार्तिकस्वीकारे तु पूर्वोक्तया रीत्या मस्जु इत्यत्र अन्त्यात् पूर्वः इत्युक्ते जकारात् पूर्वः भवति इत्युक्ते मस्नज इति जातम्। इदानीं संयोगादिः सः भवति सकारः भवति इति हेतोः लोपः सिद्ध्यति। एतावत् किं जातं तत्र संयोगः सकारणकार्यो अतः स्को संयोगादिसूत्रेण सकारस्य लोपो भवति जस्य कुत्वेन गकारो भवति चोक् इति सूत्रेण गकारस्य खरिचि सूत्रेण चर्त्वेन ककारो भवति तथा च मनक् तृ नश्चापदान्तस्य झरीयसूत्रेण अनुस्वारः भवति नकारस्य अनन्तरं सवर्णे च कृते सति मङ्क्तृ इति तृजन्तः अयं शब्दः तस्मात् सुप्रत्यये शब्दाधिकार प्रक्रियायां धाता धातारो धातारः इति वा मङ्क्ता मङ्क्तारो मङ्क्तारः इति। एवमेव मङ्क्तुं तुमुन् प्रत्यये सति मङ्क्तव्यं तवे प्रत्यये च सति एषैव प्रक्रिया अत्र भवति इति। एवं स्थिते अस्य वार्तिकस्य पूर्वोक्तस्य वार्तिकस्य सर्वात्मा प्रयोजनमस्ति वार्तिकम् अङ्गीकर्तव्यमेव किन्तु भर्ज्यमर्च्योश्च इत्येकं वार्तिकं भर्ज्यमर्च्योश्च अन्त्यात् पूर्वमिद्वक्तव्यः भरोजा मरीचयः इति। वार्तिककारः अन्यदपि एकं वार्तिकं वक्ति कथम् इत्युक्ते भर्ज्यमर्च्योश्च नाम भर्ज मर्च भृज धातुः इत्यर्थः भर्ज इत्युक्ते इक निर्देशः भृजि भर्जने इति भौवादिकः भूवादिगणे पठितः। भर्जनं नाम जलं विना तण्डुलादेः सन्तापः नाम तण्डुलादीनां सन्तापः द्वेधा भवति जलेन सह जलं विना तत्र जलं विना यः तण्डुलादेः सन्तापः भवति तस्य भर्जनम् इति। अत्र औणादिकः अच् प्रत्ययः क्रियते अस्माद् भृजु धातोः भृजु अ पुगन्तलघूपधस्य च इति सूत्रेण गुणः क्रियते ऋकारस्य गुणः अकारः स च वर्णप्रतिसूत्रानुसारेण रपरो भवति भर्जु अ इति स्थिते पुनः औणादिकः एव ईम् आगमः अत्र कर्तव्यः। यदि ईम् इत्युक्ते मित् मिदचोऽन्त्यात् परिसूत्रानुसारेण अन्त्यादचः पूर्वं क्रियते चेत् भरूजा इति न सिद्ध्यति कुतः इत्युक्ते भर्जु इत्यत्र भकारोत्तरवर्ती अकारः अन्त्यः तस्मात् परम् ऊकारः क्रियते चेत् नाम रेफजकारयोः प्राक् ऊकारः याति चेत्
भरूज इति रूपं न सिद्ध्यति। अतः वार्तिकं स्वीक्रियते चेत् भर्ज इत्यत्र जकारात् पूर्वम् ऊम् आगमः भवति, तेन भरूज भरूज ततः टापि भरूज इति सिद्ध्यति। एवमेव मरीचिः इति रूपं मर्च शब्दार्थे इति चोरादिगणे पठितः अयं धातुः। नाम मर्च इ निजन्तः चोरादित्वात् निच तस्मात् अच इहि इति पुनः औणादिकं सूत्रम्। अजन्तात् धातुः इ प्रत्ययः स्यात्। नाम मर्च इ इति निजन्तोऽयं धातुः अजन्तः इ। अनन्तरं नेरण्टि इति सूत्रेण निचः लोपः क्रियते। सम्प्रति पुनः मर्च नाम निचः लोपो जातः। अच इति सूत्रणीतः यः इ प्रत्ययः स तु अस्ति एव। इदानीम् ईम् आगमः अत्र उक्तः, पुनः औणादिके इयम् आगमः। पूर्वोक्तरीत्या सूत्रे सति मकारोत्तरवर्तीयः अकारः तस्मात् परत्वेन ईकारे सति मरीचि इति रूपं न सिद्ध्येत्। अतः वार्तिकस्वीकारे तु मर्चि इत्यत्र चकारात् पूर्वम् ईम् आगमे कृते मरीचि इति रूपं सिद्ध्यति। ततः जस्प्रत्यये मरीचयः। सूत्ररीत्या तु इदं रूपं न सिद्ध्येत् इति वार्तिकारस्य आशयः। एवं स्थिते वस्तुतः इदं वार्तिकम् अनावश्यकमेव इति प्रत्याख्यातं। कथं? स तर्हि वक्तव्यः न वक्तव्यः निपातनादेव सिद्धं। किं सिद्धम् इत्युक्ते भरूजा मरीचयः इति रूपद्वयमपि निपातनं सिद्ध्यति। किं निपातनम् इत्युक्ते भरूजा शब्दः अङ्गुल्यादिषु पठ्यते, मरीचि शब्दः बाह्वादिषु इति भाष्यम्। अस्य भाष्यस्य आशयः विवरीयते। अस्य वार्तिकस्य प्रयोजनद्वयमुक्तं। भरूजा मरीचि शब्दयोः सिद्धि, किन्तु अङ्गुल्यादिभ्यष्ठक् इति तद्धितप्रकरणे एकं सूत्रमस्ति। अङ्गुल्यादिगणपठितेभ्यः शब्देभ्यः इवार्थे ठक् प्रत्ययः विधीयते। यथा अङ्गुली इव आङ्गुलिकः। तस्मिन् अङ्गुल्यादिगणे नाम अङ्गुल्यादिभ्यष्ठक् इति सूत्रे यः अङ्गुल्यादिगणः अस्ति तत्र भरूजा इति शब्दः भगवता पाणिनिना पठितः। तत्र उदाहरणं भवति भरूजा इव भारूजिकः। अत्रापि इवार्थे अयं ठक् प्रत्ययः। एतावता पाणिनिः स्वयम् अङ्गुल्यादिगणे इमं शब्दम् उच्चारितवान्। अनेन किं ज्ञायते? अन्यथा प्रयोगे प्राप्ते अन्यथा प्रयोगकरण निपातम्। मिदचोन्त्यात्परिसूत्रं स एव विरचयामास। तत्सूत्रानुसारेण अन्त्यादचः परत्वेन तस्य ऊम् आगमस्य प्रवृत्तौ इदं रूपं न सिद्ध्येत्। किन्तु भरूजा इति अन्यथा प्रयोगे प्राप्ते अन्यथा निपातनमिति हेतोः अङ्गुल्यादिगणे निपातनात् भरूजा शब्दः सिद्ध्यति। द्वितीयः शब्दः कः उक्तः? मरीचि शब्दः। अत्रापि बाह्वादिभ्यश्च इत्येकं सूत्रं तद्धितप्रकरणे एव। अत्र अपत्यार्थे ई प्रत्यय विधायकमिदं सूत्रं। बाहोः अपत्यं पुमान् बाहविः। एवं मरीचेः अपत्यं पुमान् मारीचनो बाह्वादिगणे अयं मरीचि शब्दः अस्ति। मारीचिः इत्थम् अनया रीत्या भरूजा इति शब्दः अङ्गुल्यादिगणे पठितः, मरीचि शब्दः बाह्वादिगणे पठित हेतोः गणद्वये निपातितत्वेन सिद्धत्वात् इदं वार्तिकं भगवता भाष्यकृता प्रत्याख्यातम्। अनया रीत्या अस्मिन् पाठे विचारिताः अंशाः सन्ति यथा आगमशब्दनिर्वचनं, स्थूलतः सूत्रव्याख्यानं, स्थानषष्ठ्याः प्रत्ययपरत्वस्य च अयमुपादः इति निरूपणं, सत्यविसम्भवे बाधकत्वम् इति लौकिकदृष्टान्तेन प्रतिपादनं, मग्नः मङ्क्ता इत्यादिरूपसिद्धये अन्त्यात् पूर्वो मश्चेर्मिद्वक्तव्यः इति वार्तकस्य आवश्यकता, भरूजा मरीचि शब्दयोः निपातनादेव सिद्धत्वात् भर्ज्यमर्ज्योऽसि इति वार्तकस्य प्रत्याख्यानम् अनावश्यकता इत्येवमाद्याः अंशाः अस्मिन् पाठे विस्तरेण विचारिताः इति शम्।